नासदासीन्नो सदासीत् तदानीं नासीद्रजो नो व्योमा परो यत् किमावरेवः कुहकस्य शर्मन् अम्भः किमासीद् गहनं गभीरम् न मृत्युरमृतम् तर्हि न रात्र्या अह्न आसीत् प्रकेतः आनीतवातग्स्वधया तदेकम् तस्माद्धान्यनः परः किञ्चनासा तम आसीत् तमसा गूढमग्रे प्रकेतम् सलिलगुम् सर्वमा इदम् तुच्छेनाभ्यपिहितं यदासीत् तमसस्तन्महिना जायतैकम् कामस्तदग्रे समवर्तताधि मनसोरेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रतीष्या कवयो मनीषा तिरश्चीनो विततो रश्मिरेषाम् अधस्विदासीदुपरि स्विदासीत् रेतोधा आसन् महिमान आसन् स्वधा अवस्थात् प्रयति परस्तात् को अद्धा वेद कह्य प्रवोचत् कुत आजाता कुतैयं विसृष्टिः अर्वाग्देवा अस्य विसर्जनाय अथा को वेदयत आबभूव इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्ष परमे व्योमन्।